गुजराते विधानसभा निर्वाचनस्य प्रथमचरणाय मतदानम् अद्य सौराष्ट्र कच्छ दक्षिण गुजरातं समेत्य ऊनविंश जनपदानां 89 आसनेभ्यः प्रातः 8 वादनात् मतदानं प्रारप्स्यते। 87,700 प्रत्याशिनां राजनीतिकः भाग्यनिर्णयः भविष्यति। गुजरात विधानसभा निर्वाचनस्य द्वितीयचरणाय प्रचारः उष्णायते। भाजपादलस्य वरिष्ठनेता प्रधानमन्त्री नरेन्द्र मोदी अद्य गुजराते निर्वाचनजनसभाः विधास्यति। तत्र कांग्रेस आम आदमी पार्टीति दले अपि मतदातॄन् आक्रष्टुं महत् प्रयतेते। दिल्ल्यां नगरनिगम निर्वाचन प्रचारे सर्वाणि दलानि सबलं प्रवर्तन्ते। भारतीय जनता पार्टी कांग्रेस आम आदमी पार्टीति दलानां मुख्य प्रचारकाः जनसभाः सहैव प्रतिगृहं सम्पर्कमपि साधयन्ति। नागालैंड प्रदेशे अद्य 23तमः हॉर्नबिल उत्सवः प्रारप्स्यते। उपराष्ट्रपतिः जगदीप धनखड़ वर्यः मुख्यातिथित्वेन अस्य 10 दिवसीय महोत्सवस्य उद्घाटन समारोहे सम्मिलितः भविष्यति। भारतम् अद्य आधिकारिकरूपेण G20 समूहस्य आध्यक्ष्यं ग्रहीष्यति। दिल्ली स्थिते सुषमा स्वराज भवने विदेशमन्त्रिणा सह 75 स्थलेभ्यः युवानः कार्यक्रमे भागं ग्रहीष्यन्ति। लाल किला इति रक्तदुर्गेण समं समग्रे देशे शतैतिहासिकेषु स्थलेषु अद्यतः डिसेम्बर 7 दिनाङ्कपर्यन्तं विशेष प्रकाशसज्जा भविष्यति। भारतीयाधिकोषमद्य प्रत्यक्ष आंकिकीय मुद्रायाः प्रथमपरियोजनाम् उद्घाटयिष्यति। मुम्बई, नवदिल्ली, बेंगलुरु, भुवनेश्वर नगरेषु प्रारप्स्यते परियोजना। प्रत्यक्ष आंकिकीय मुद्रायै 8 अधिकोषाः चिताः सन्ति। क्रीडावार्तायां पादकन्दुक विश्वचषक स्पर्धायां डी समूहस्य द्वन्द्वेषु परिवर्तनं। ट्यूनीशिया दलेन गतविजेतारं फ्रांस दलं 1-0 अंकान्तरालेन परास्तीकृतम्। ऑस्ट्रेलिया दलं डेन्मार्क दलं पराजित्य प्रागुपान्त्यचक्रे प्रविष्टम्। जी समूहस्य अन्तिमे द्वन्द्वे विजयेन सह अर्जेन्टीना दलस्यापि प्रागुपान्त्यचक्रे प्रवेशः। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। गुजराते विधानसभा निर्वाचनानां प्रथमचरणाय अद्य मतदानानि आयोजयिष्यन्ते। एषा मतदान प्रक्रिया तत्र प्रातः 8 वादनात् आरभ्य सायं 5:30 वादनं यावत् प्रचलिष्यति। एतस्मिन् चरणे कच्छ, सौराष्ट्र, दक्षिण गुजरातं समेत्य 19 जनपदेषु व्यापृतेभ्यः 89 आसनेभ्यः मतदानं भविष्यति। 70 महिलाः समेत्य कुल 88,100 प्रत्याशिनः अत्र निर्वाचने स्पर्धन्ते। प्रमुख प्रत्याशिषु कांग्रेस दलस्य वरिष्ठः नेता अर्जुन मोरवाडिया, परेश धनानी, इंद्रानिल राज्यगुरुः अथ आम आदमी पार्टीति दलस्य मुख्यमंत्री पदाय प्रत्याशिनः ईशुदान गढ़वी, गोपाल इटालिया सन्निभाः दिग्गजाः सन्ति। निर्वाचनायोगस्य अनुसारं प्रथमे चरणे 3,425,000 मतदानकेन्द्रेषु मतदानानि आयोजयिष्यन्ते। एतेषु 1,70,000 मतदानकेन्द्राणि ग्रामीणक्षेत्रेषु स्थापितानि सन्ति। तत्र 89 मतदानकेन्द्राणि पर्यावरणानुकूलितानि स्थापितानि सन्ति। तत्रैव 11,600 मतदानकेन्द्रेषु महिला कर्मचारिणः कार्यभालं सम्भालयन्ति। निर्वाचनायोगेन शान्तिपूर्णं मतदानं सुनिश्चेतुं तत्र राज्ये सुरक्षायाः व्यापकाः प्रबन्धाः प्रकल्पिताः सन्ति। गुजरात प्रदेशे विधानसभा निर्वाचनस्य द्वितीयचरणाय निर्वाचन प्रचारः सजवं प्रवर्तते। सर्वेषां राजनीतिकदलानां नेतारः मतदातॄन् आक्रष्टुं सबलं प्रयतन्ते। भारतीय जनता पार्टीति दलस्य वरिष्ठनेता प्रधानमन्त्री नरेन्द्र मोदी अद्य कालोल, छोटा उदयपुर, हिम्मतनगरेषु जनसभाः सम्बोधयिष्यति। प्रधानमन्त्री मोदी श्वः अपि निर्वाचनजनसभाः विधास्यति। तत्र कांग्रेस, आम आदमी पार्टी इत्यादीनि दलानि अपि निर्वाचनप्रचारे संलग्नाः सन्ति।
कांग्रेस दलस्य अध्यक्षः मल्लिकार्जुन खड़गे अद्य नैकाः जनसभाः सम्बोधयिष्यति। कांग्रेस दलस्य प्रदेशाध्यक्षः जगदीश ठाकोरः नेतारः अपि प्रत्याशीनां पक्षे प्रचारं विधास्यन्ति। अपरपक्षे आम आदमी पार्टीति दलस्य राष्ट्रीय संयोजकः अरविंद केजरीवालः पंजाब प्रदेशस्य मुख्यमंत्री भगवंत मानः हरभजन सिंहश्च अहमदाबाद नगरे पदयात्रां विधास्यन्तः। मुख्य निर्वाचनायुक्तेन राजीव कुमारेण गुजरातस्य मतदातारः अधिकाधिकसंख्यायां मतदानाय निवेदिताः सन्ति। Gujarat is celebrating Festival of Democracy today. On behalf of Election Commission, my sincere appeal to all 4.9 crore voters of Gujarat to vote today and also on 5th December during the second phase of the elections. There are over 4 lakh PWD voters and 9.8 lakh senior citizen voters in Gujarat. We are giving them all facilitations. This is the occasion to give equity and equality and show respect to them. Participation of over 10,000 centenarian voters, 100 वर्ष से ऊपर के 10,000 voters and PWD voters should be an inspiration for all of us, especially our young voters. दरअसल कमीशन ने 182 से अधिक मतदान केंद्रों का प्रबंधन हमारे PWD कर्मचारियों को दिया है और इन बूथ्स पर वही आपका वोट डलवाएंगे। ये उनके एक एम्पावरमेंट का प्रयास है। इसी तरह 1274 बूथ पर सभी महिला कर्मचारी तैनात रहेंगी और वे आपका वोट डलवाएंगी। आई एम ऑल्सो ग्लैड टू शेयर दैट 4,77,000 फर्स्ट टाइम वोटर्स वुड एक्सरसाइज their franchise in these elections. And of these, over 3.3 lakh young voters have been added because of the recent electoral reforms using 4 qualifying dates including 1st October 2022. मैं सभी युवा मतदाताओं से मतदान करने की पुरजोर अपील करता हूँ। वोट के लिए बटन भी उसी तरह से दबाएं, उतने ही शौक से दबाएं, उतनी ही प्रसन्नता से दबाएं, उतने ही इन्वॉल्व होकर दबाएं जैसे कि दोस्तों से बात करते समय, फ़ोन पर सोशल मीडिया पे बात करते समय वो फ़ोन पर बटन दबाते हैं। युवा मतदाताओं को मोटिवेट और इंस्पायर करने के लिए पहली बार 33 मतदान केंद्रों का प्रबंधन पूरी तरह से युवा मतदान दलों के द्वारा किया जाएगा। ये वो कर्मी हैं जो अभी रिसेंटली अपॉइंट हुए हैं और 33 बूथ पर आपका स्वागत करेंगे और आपसे मतदान कराएंगे। आई ऑल्सो अपील टू ऑल द सिटीजन्स ऑफ गुजरात टू कम फॉरवर्ड एंड डिफीट urban apathy in all its forms. In recently held polling in Himachal, voting percentage has set a record of 75% voting. It is over to Gujarat now. अब गुजरात की बारी है कि लोकतंत्र के पर्व में हिमाचल की तरह अधिक से अधिक भाग लेकर मतदान में नया कीर्तिमान स्थापित करें। दिल्ल्यां नगर निगम निर्वाचन प्रचाराय सर्वाणि दलानि सबलं प्रयतन्ते। भारतीय जनता पार्टी, कांग्रेस, आम आदमी पार्टी इत्येतेषां दलानां मुख्य प्रचारकाः जनसभाः सहैव प्रतिगृहं सम्पर्कमपि विदधते। भारतीय जनता पार्टीति दलस्य नेतारः प्रचारे प्रवृत्ताः सन्ति। केन्द्रीय मन्त्रिणः नैकेषां प्रदेशानां मुख्यमन्त्रिणः निर्वाचन प्रचारे संलग्नाः सन्ति। बुधवासरे भारतीय जनता दलं 14 स्थानेषु विजय संकल्प मार्ग कार्यक्रमम् आयोजितवत्। अस्मिन् नैके केन्द्रीय मन्त्रिणः, केन्द्रशासित प्रदेशानां मुख्यमन्त्रिणः अपि उपस्थिताः आसन्। तत्र आम आदमी पार्टीति दलं प्रचारे दिल्ल्याः मुख्यमन्त्री केजरीवालः सह प्रतिगृहं सम्पर्कं विधत्ते। बुधवासरे तेन मतानि याचितानि। कांग्रेस दलस्य नेतारः अपि पदयात्राभिः समर्थनं याचन्ते। कांग्रेस दलेन नगर निगम निर्वाचनस्य प्रचाराभियाने कांग्रेस प्रशासनस्य 15 वर्षाणां कार्यकालस्य उपलब्धीनां विवरणं प्रदीयते। नागालैंड प्रदेशे अद्य 23तमः हॉर्नबिल उत्सवः प्रारप्स्यते। उत्सवोऽयं नागा विरासत ग्रामे आयोक्ष्यते। उपराष्ट्रपतिः जगदीप धनखड़-वर्यः मुख्यातिथित्वेन अस्य 10 दिवसीय महोत्सवस्य उद्घाटन समारोहे सम्मिलितः भविष्यति।
कार्यक्रमे भारतदेशे फ्रांसदेशस्य राजदूतः इमैनुएलः, दक्षिण एशियायाः व्यापार आयुक्तः, पश्चिम एशियायाः ब्रिटिश उप उच्चायुक्तः एलेन गेमेलः, भारते ऑस्ट्रेलिया देशस्य उच्चायुक्तः बैरी ओ फैरेलः अपि उद्घाटन समारोहे सम्मिलिताः भविष्यन्ति। गुरुवासरः भारतीय मुद्रायाः इतिहासे नूतनं पदक्षेपं दर्शयिष्यति। अद्य भारतीयारक्षि अधिकोषेण रिटेल इति प्रत्यक्ष आंकिकीयं रूप्यकं प्रारप्स्यते। प्रत्यक्षांकिकीय मुद्रा क्षेत्रे भारतीयाधिकोषस्य अन्तर्गतम् इयं प्रथमा परियोजना अस्ति। अनया योजनया क्रेतारः विनिमयेन सहैव आपणात् क्रयणमपि कर्तुं पारयिष्यन्ति। प्राथम्येन आंकीय रूप्यकमिदं मुम्बई, दिल्ली, बेंगलुरु, भुवनेश्वर नगरेषु 4 अधिकोषेषु प्रारप्स्यते। ततः प्राक् प्रथमे चरणे अन्येषु अहमदाबाद, गंगटोक, गुवाहाटी, हैदराबाद, इंदौर, कोच्चि, लखनऊ, पटना, शिमलेति 9 नगरेषु अपि अस्य क्रय-विक्रयस्य व्यवस्था भविष्यति। अवधेयं यत् नवंबर मासस्य प्रथमे दिनाङ्के भारतीयाधिकोषेण स्फीतांशे अंकीय रूप्यकाणां प्राथमिकी परियोजना प्रारब्धा आसीत्। अस्य वैशिष्ट्यमिदमस्ति यत् अन्तर्जालं विनापि अस्य प्रयोगः भविष्यति। एतेन अर्थव्यवस्था दृढा भविष्यति इति संभाव्यते। विश्वे आपूर्ति श्रृंखलायाः महत् संकटः ऊर्जा संकटः रूस यूक्रेनयोर्मध्ये युद्धः च प्रवर्तन्ते। निखिले विश्वे महार्घता माने वृद्धिः अर्थव्यवस्थासु अपचितिः दृश्यते। एतस्मिन् उत्पद्यमाने वैश्विक समस्या समये भारतीयार्थव्यवस्थायां कथञ्चित् उपशमस्थितिः दृश्यते इति सन्तोषदा सूचना। द्वितीये त्रैमासिके काले देशस्य सकलगृहोत्पादमानं 3.6% अस्ति। प्रथमे त्रैमासिके सकलगृहोत्पादमानं 13.3% आसीत्। व्यापार, परिवहन, संचार, प्रसारण सम्बद्धासु सेवासु महद्वृद्धिः अभवत्। महार्घता मानमपि नियन्त्रितुं सन्तुलितं चास्ति, येन भारतीयार्थव्यवस्था स्थिरा वर्तते। मुख्यार्थिक परामर्शकेण कथितं यत् गते त्रैमासिके काले भारतस्य विकासमानं प्रायः 9% अधिकम् अथ विश्वे सर्वाधिकम् अस्ति। प्रधानमन्त्री परीक्षा पे चर्चा इत्याख्ये कार्यक्रमे प्रतिभागिता विषये ट्वीट माध्यमेन संदिशते। अहं परीक्षार्थिनः तेषाम् अभिभावकान् शिक्षकान् परीक्षा पे चर्चा इत्यस्य रुचिकरासु गतिविधिषु भागग्रहणार्थं निवेदयामि। आगच्छन्तु, अस्माभिः स्वीयेभ्यः छात्रेभ्यः उद्वेगमुक्तपरिवेशः प्रदातव्यः। भारतम् अद्य आरभ्य प्रतिष्ठितस्य महत्वपूर्णस्य च G20 समूहस्य औपचारिकतया अध्यक्षता कार्यभारं ग्रहीष्यति। भारताय एषः महान् अवसरः अस्ति, येन देशः विश्वमञ्चे प्रतिष्ठां प्राप्स्यति। भारतस्य एकवर्षात्मकः एषः अध्यक्षतापरः अवधिः अग्रिमवर्षात्मकं नवंबर मासान्तं यावत् प्रवर्तयिष्यते। अत्रावधौ भारतेन 32 विभिन्नेषु क्षेत्रेषु प्रायः 200 सभाः आयोजयिष्यन्ते। अत्रावसरे अधिदेशं 100 ऐतिहासिकेषु स्थलेषु G20 प्रतीकचिह्नपुरस्सरं प्रकाशसज्जाः करिष्यन्ते। अथ नैके कार्यक्रमाः आयोजयिष्यन्ते। अवधेयं यत् बालीस्थले G20 शिखरसम्मेलने प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् आसीत् यत् भारतस्य अध्यक्षता समावेशी, महत्वाकांक्षी, निर्णायक कार्योन्मुखी च भविष्यति। ध्येयं यत् जगतः सर्वाधिक बृहत्तमासु G20 अर्थव्यवस्थासु G20 समूहः सहभागितां करोति। साम्प्रतं खाद्य संकटापूर्ति श्रृंखलायाः सुचारु सञ्चालनम् अथ ऊर्जा संकट समस्यायाः सम्मुखीकरणस्य समाह्वानं भारतस्य सम्मुखम् अस्ति। तदर्थं भारतस्य लक्ष्यं सतत सर्वस्पर्शी समावेशी विकासं प्रति कार्याचरणम् अस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।